सर्वेभ्यो नमो नमः। भारतस्य संविधानम् उद्देशिका वयं भारतस्य जना भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं तस्य समस्तान् नागरिकान् च सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्ते आस्थाया धर्मस्य उपासनाया अवसरस्य च समतां प्राणवेषु तेषु सकलेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च विश्वायां बन्धुतां वर्धयितुं अस्याम् अस्मदीयायां संविधानसभायाम् अद्य क्रिस्तीये नवचत्वारिंशत् अधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षड् अधिकं द्विसहस्रतमे त्रिक्रमे वर्षे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एते निधं संविधानम् अङ्गीकृतम् अधिनियतम् आत्मार्थितं च कुर्महे। धन्यवादः।